श्रीमहामृत्युञ्जय स्तोत्रम्। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलय स्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्ति स्थिति संहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शताव्रतं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगः पीडितं कर्म बन्धनः। तावक स्तौ गतः प्राणस्तौ चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं
नागाभरणभूषितम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति आनन्दं परमं नित्यम् कैवल्यपददायिनम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति अर्धनारीश्वरं देवम् पार्वती प्राणनायकम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति प्रलय स्थितिकर्तार मादिकर्तारमीश्वरम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षम् चन्द्रार्धकृतशेखरम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति गंगाधरं शशिधरम् शङ्करं शूलपाणिनम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति अनाथः परमानन्दम् कैवल्यपदगामिनम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति स्वर्गापवर्गदातारम् सृष्टिस्थित्यन्तकारणम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यम् यावदायुररोगताम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति शिवेशानां महादेवम् वामदेवं सदाशिवम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति उत्पत्ति स्थिति संहार कर्तारमीश्वरं गुरुम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति मार्कण्डेय कृतं स्तोत्रम् यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नागरीचौरभयं क्वचित् शताव्रतं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रम् सर्वसिद्धिप्रदायकम् मृत्युञ्जय महादेव त्राहि मां शरणागतम् जन्म मृत्यु जरा रोगः पीडितं कर्म बन्धनः तावक स्तौ गतः प्राणस्तौ चित्तोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाक्ष्यमनं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवम् किं नु मृत्युः करिष्यति अर्धनारीश्वरं देवम् पार्वती प्राणनायकम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति प्रलय स्थितिकर्तार मादिकर्तारमीश्वरम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनम् नमामि शिरसा देवम् किं नु मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवम्
किं नु मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति उत्पत्ति स्थिति संहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शताव्रतं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगः पीडितं कर्म बन्धनः तावक स्तौ गतः प्राणस्तौ चित्तोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाक्ष्यमनं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति प्रलय स्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति उत्पत्ति स्थिति संहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शताव्रतं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगः पीडितं कर्म बन्धनः तावक स्तौ गतः प्राणस्
तौ चित्तोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाक्ष्यमनं जपेत्। नमः शिवाय सांबाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलय स्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्ति स्थिति संहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौर्यभयं क्वचित्। शताव्रतं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्म मृत्यु जरा रोगः पीडितं कर्मबन्धनः तावक स्तौ गतः प्राणस्तौ चित्तोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाक्ष्यमनं जपेत्। नमः शिवाय सांबाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं
किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलय स्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्ति स्थिति संहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शताव्रतं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्म मृत्यु जरा रोगः पीडितं कर्म बन्धनः तावक स्तौ गतः प्राणस्तौ चित्तोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाक्ष्यमनं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलय स्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं
नमामि शिरसा देवं किं नु मृत्युः करिष्यति अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शताव्रतं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगः पीडितं कर्मबन्धनः तावक स्तौ गतः प्राणस्तौ चित्तोऽहं सदा मृड इति विज्ञापदेवेशं त्र्यम्बकाक्ष्यमनं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतकलेशनाशाय योगिनां पतये नमः इति श्री महामृत्युञ्जय स्तोत्रम् श्री शिवार्पणमस्तु। ओम श्री सांब सदाशिवाय नमः।